गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ಓಂ ಓಂ ಈಗ ನಾನು ಅತ್ರ ಆಕ್ಷೇಪಂ ಕರೋತಿ ಪೂರ್ವಪಕ್ಷಿ ನನು ಮೃತ್ಯುವಾತ್ಮಭಾವಃ ಪೂರ್ವತ್ರ ಜ್ಞಾನಕರ್ಮಣೋಃ ಫಲಸ್ಯ ಪೂರ್ವಕರ್ಮಜ್ಞಾನೋದ್ಭವಪ್ರಕಾಶನಾರ್ಥಂ ಇತಿ ಚೇತ್ ವಾಕ್ಯ ಬಿಟ್ಟಿದ್ದೇನೇನು नो ज्ञानकर्मणोः फलमुक्तं सारी एकं वाक्यं त्रुटितं ननु मृत्युवात्मभावः पूर्वत्र ज्ञानकर्मणोः फलमुक्तं पूर्वत्र इत्युक्ते अतीतब्राह्मणे उक्तं ज्ञानकर्मणोः फलम् ಅಂದರೆ ज्ञानोपासनयोः समुच्चितयोः ज्ञानोपासनयोः फलं मृत्युवात्मभावः मृत्योः आत्मभावः फलम् इति उक्तम्। अस्मिन् ब्राह्मणे उद्गीतज्ञानकर्मणोस्तु मृत्युवात्मभाव अतिक्रमणं मृत्योरात्मभावात् अतिक्रमणं फलं वक्षति। तत्रोक्तफलम् अत्रोक्तफलं पश्य। पूर्वं किं फलमुक्तं मृत्योरात्मभावः फलं फलत्वेन उक्तम्। अत्रोक्तं मृत्योः आत्मभावस्यापि अतिक्रमणमुच्यते। मृत्योः आत्मभावस्य अतिक्रमणम् अत्र उच्यते। एवं फलभेदो अस्ति। अतः भिन्नविषयत्वात् అంటే भिन्नफलकत्वात् फलं भिन्नमस्ति। अतः भिन्नविषयत्वात् फलस्य फलं भिन्नविषयकमस्ति न पूर्वज्ञानोद्भवप्रकाशनार्थम्। अतः न शक्यते वक्तुम् एतद्ब्राह्मणं पूर्व ಅಂದರೆ अतीतब्राह्मणे प्रतिपादितस्य कर्मोपासनयोः उद्भवप्रकाशनार्थं। कर्मणः उद्भवं ज्ञानस्य उद्भवं तु विस्तरेण चर्चितं पूर्वस्मिन् पाठे एवं किल अस्माभिः आवाभ्याम् ಅಂದರೆ ಶಾಸ್ತ್ರೋಕ್ತ कर्मणः उद्भवः उत्पत्तिः ज्ञानस्य उपासनस्य उत्पत्तिः कर्मोपासनयोः उत्पत्तिः अस्मिन् ब्राह्मणे प्रतिपादितम् इति यदुक्तं तद्विस्तरेण विचारितम् आवाभ्याम्। अत एव कर्मज्ञानोद्भवप्रकाशनार्थं तत् प्रतिपादनार्थम् इदं ब्राह्मणम् आरभ्यते इति न युज्यते न युक्तम् इति चेत् इति आक्षेपः। तदर्थं न किन्तु अन्यार्थमेव भवेत् तदर्थं न इति भवति। अत्र सिद्धान्तीभूते नायं दोषः। अत्र दोषो नास्ति। किम् अज्ञादित्य आत्मभावत्वात् उद्गीतफलस्य अत्रोक्तम् उद्गीतोपासनम्। अत्र तृतीयब्राह्मणे उद्गीतब्राह्मणे किमुक्तम् उद्गीतोपासनं वक्ष्यते। अस्मिन् तृतीयब्राह्मणे पठ्यमाने उद्गीत उपासनं वक्ष्यते। अस्य उद्गीतोपासनस्य फलं किम् अग्न्य आदित्व आत्मभावत्वात्। अग्निभावः आदित्य आत्मभावः। अग्नि आदित्य इत्युक्ते हिरण्यगर्भ एव। अग्नि आदित्ययोः अग्नेर्वा आदित्यस्य वा उभयोरेक एव अर्थः। अग्नि आदित्य आत्मभावत्वात् उद्गीतफलस्य उद्गीतफलं किम् उद्गीतोपासनस्य फलं किम् इत्युक्ते आदित्य आत्मभावः अथवा अग्नि आत्मभावः उभयोरपि एक एव अर्थः तदेव फलम्। अत्र फलं भिन्नम् इति आक्षेपकेन पूर्वपक्षिणा उक्तं। सिद्धान्तिना उच्यते फलभेदो नास्ति। अत्रापि पूर्वस्मिन् ब्राह्मणे यत् फलमुक्तं मृत्युवात्मभावः इत्युक्ते अज्ञादित्य आत्मभावः अज्ञादित्ययोरात्मभावः तदेव अज्ञादित्ययोरात्मभावः अत्रापि उच्यते। उद्गीतोपासनस्य फलं तदेव फलमेव तत्र उच्यते। किञ्चित्तु पूर्वत्रापि एतदेव फलमुक्तं। पूर्वत्रापि पूर्वस्मिन् ब्राह्मणे एतदेव फलमुक्तं। कथम्
एतासां देवतानाम् एको भवति इति मन्त्रः अन्ते उक्तमिति भाति अन्तिममन्त्रेण एतासां लास्ट् सेण्टेन्स् लास्ट् अल्लवे एतासां देवतानाम् एको भवति सेवेन्त् मन्त्रस्य अन्तिमवाक्यं सप्तम अतीतब्राह्मणे 1 to 7 ಅಲ್ಲಿ ನಂಬರ್ ಹಾಕಿದ್ದಾರಾ? ಓಕೆ 1 to 7 ಅಂದರೆ ಲಾಸ್ಟ್ನಲ್ಲಿ 1 to 7ನಲ್ಲಿ ಏತಾಸಾಂ ದೇವತಾನಾಂ ಏಕೋ ಭವತಿ ಅಂದರೆ ಆದಿತ್ಯ ರೂಪ ಆದಿತ್ಯ ಅಂದರೆ ವಿರಾಟ್ ರೂಪ ವಿರಾಡಗ್ನಿ ವಿರಾಡಾದಿತ್ಯ ಇತಿ ಅಂದರೆ ವಿರಾಡಗ್ನಿ ಭವತಿ ಅಥವಾ ವಿರಾಡಾದಿತ್ಯೋ ಭವತಿ ವಿರಾಡ್ ರೂಪ ಅಗ್ನಿ ವಿರಾಡ್ ರೂಪ ಆದಿತ್ಯೋ ಭವತಿ ಇತಿ ಪೂರ್ವಂ ಫಲಮುಕ್ತಂ ತದೇವ ಫಲಂ ಅತ್ರಾಪಿ ಉಚ್ಯತೆ ಅತ ಏವ ಉಭಯೋಃ ಫಲಭೇದೋ ನಾಸ್ತಿ ಅತ ಏವ ಮದುಕ್ತಮೇವ ಸತ್ಯಂ ಸಿದ್ಧಾಂತಿನ ಕಿಮುಕ್ತಂ ತತ್ ಕರ್ಮೋಪಾಸನಯೋಃ ಉತ್ಪತ್ತೇಃ ಪ್ರಕಾಶನ ಪರಃ ಉತ್ಪತ್ತಿಂ ಪ್ರಕಾಶಯತಿ ತದೇವ ಅತ್ರ ವಿಶೇಷಃ ಉದ್ಗೀತಬ್ರಾಹ್ಮಣೇ ಇತ್ಯುಚ್ಯತೆ ಪುನರಪಿ ಆಕ್ಷೇಪಂ ಕರೋತಿ ನನು ಮೃತ್ಯುವತಿಕ್ರಾಂತಃ ಇತ್ಯಾದಿ ವಿರುದ್ಧಂ ಮೃತ್ಯುಂ ಅತಿಕ್ರಾಂತಃ ಇತಿ ಫಲಂ ಅತ್ರೋಚ್ಯತೆ ಕುತ್ರ ತೃತೀಯ ಬ್ರಾಹ್ಮಣೆ ಮೃತ್ಯೋರತಿಕ್ರಮಣಂ ಮೃತ್ಯುಮತಿಕ್ರಾಂತಃ ಇತಿ ಶಬ್ದಂ ಕುತ್ರ ಅನ್ವೇಷ್ಟವ್ಯಂ ಮೃತ್ಯುಮತಿಕ್ರಾಂತಃ ಇತಿ ಕುತ್ರಚಿದಸ್ತಿ ತೃತೀಯ ಬ್ರಾಹ್ಮಣೆ ಮೃತ್ಯುಮತಿಕ್ರಾಂತಃ ಇತಿ ಕುತ್ರಚಿದಸ್ತಿ ತೃತೀಯ ಬ್ರಾಹ್ಮಣೆ ಅಂದರೆ ತೃತೀಯ ಬ್ರಾಹ್ಮಣೆ ಪ್ರತಿಪಾದಿತಂ ಉದ್ಗೀತೋಪಾಸನಸ್ಯ ಫಲಂ ಮೃತ್ಯೋರತಿಕ್ರಮಣಮುಚ್ಯತೆ ಅತೀತಬ್ರಾಹ್ಮಣೆ ತು ಮೃತ್ಯೋರಾತ್ಮಭಾವಃ ಉಚ್ಯತೆ एवं फलभेदो अस्ति पूर्वस्मिन् ब्राह्मणे मृत्योः आत्मभावप्राप्ति आत्मभावः अत्र तु मृत्योरतिक्रमणं भेदः अस्ति न वा भेदः अस्त्येव अस्यापि तात्पर्यमुच्यते अस्यापि प्रतिवचनमुच्यते भाष्यकारेण न स्वाभाविकपाप्मासङ्गविषयत्वात् अतिक्रमणस्य अत्र मृत्योरतिक्रमणमुक्तं सत्यम् अत्र तृतीय ब्राह्मणे मृत्योः अतिक्रमणमुक्तं किन्तु तत्र मृत्योस्वरूपं भिन्नं मृत्युस्वरूपम् अत्रोक्तमृत्युस्वरूपं तत्रोक्तमृत्युस्वरूपं भिन्नमेव वर्तते अत्रोक्तमृत्यु तत्र पूर्वस्मिन् ब्राह्मणे उक्तः मृत्युः हिरण्यगर्भः मृत्योः स्वरूपभूतः हिरण्यगर्भः अत्र मृत्युः अत्र तृतीय ब्राह्मणे उद्गीत ब्राह्मणे उक्तः मृत्युः अन्यः जीवस्य मृत्युः अत्र उक्तः तत्र सर्वेषां जीवानां जगतः मृत्युः सः जगतः मृत्युः इत्युक्ते अन्यस्य मृत्युः स्वयं भवति अन्यस्य मृत्युः इत्युक्ते कालरूपः कालः अन्यस्य मृत्युर्भवति कालः स्वयं मृत्युः इत्युक्ते सः हिरण्यगर्भः कालस्वरूपः कालान्तर्गत परिमितपदार्थानां मृत्युर्भवति सर्वाणि आत्मनि अन्तर्भावयति इति सर्वाणि कालः स्वस्मिन् अन्तर्भावयति कालः सर्वान् पदार्थान् सर्वान् जीवान् आत्मनि अन्तर्भावयति इति सर्वेषां मृत्युर्भवति मृत्युरित्युक्ते नाशकः अन्यस्य नाशको भवति स्वयं न नश्यति अत एव हिरण्यगर्भः मृत्युस्वरूपः अत्रोक्तमृत्युः जीवानां मृत्युः इत्युक्ते स्वाभाविकपाप्मासङ्गविषयत्वात् मृत्युशब्दस्य अन्योपि अर्थः अस्ति जीवानां यो स्वाभाविकगुणाः सन्ति दट् इन्स्टिङ्क्टिव् गुणाः स्वाभाविक इत्युक्ते इन्स्टिङ्क्टिव् इति आङ्ग्लवाण्याम् उच्यते इन्स्टिङ्क्टिव् धर्माः कः पाप रागद्वेषौ अहङ्कारः अभिमानं स्वाभाविकदोषाः ये सन्ति रागः द्वेषः स्वाभाविकपापबुद्धिरस्ति स्वाभाविकपापबुद्धि किमर्थं स्वार्थ एव स्वाभिमानं स्वार्थः एव पापबुद्धिप्रेरकं जीवः स्वभावेनैव स्वार्थः
स्वभावेनैव स्वार्थी स्वार्थः किमर्थं तस्य अभिलाषा अस्ति कर्ता भोक्ता भोक्तृत्वमस्ति जीवस्य भोक्तृत्वमस्ति सुखापेक्षा अस्ति दुःखनिवृत्त्यपेक्षा सुखापेक्षा अस्ति जीवः स्वयं न आनन्दस्वरूपः सी अत्र जीवः स्वयं स्वभावेनैव पापी स्वभावेन पापी इत्युक्ते स्वभावेन पापं करोति इत्यर्थः तथा बैबल् ग्रन्थेषु उक्त स्वाभाविक पापं तत्तु अन्यत् तत्पापस्तु तेन न अनुष्ठितं पापं तत्तु अन्यस्मात् पूर्वैराचरित पापं गृह्णाति अत्र स्वयम् आचरितं पापं स्वाभाविक पाप्मा इत्युक्ते श्रीचरणैरुच्यते अविद्योद्भूत स्वाभाविक आसंगरूप पापे अविद्याजन्य अविद्या इत्युक्ते अध्यास देहेन्द्रिय मनांसि आत्मनि मन्यते अहं देहोहम इंद्रियाण्यहम मनः अहम इति देह इंद्रिय मनस्सु आत्मभावं करोति अध्यासं करोति इत्युक्ते अध्यस्तरूप एव जीवः अध्यासवशात् आत्मनि न्यूनत्वम् अल्पत्वं मन्यते अल्पत्वम् इत्युक्ते भोक्तारं मन्यते देहेन्द्रियादिषु अभिमानवशात् स्वयं कर्ता भोक्ता भवति भोक्तृत्वमस्ति आसक्तिरस्ति भोगासक्तिरस्ति भोगासक्त्यर्थं कर्माचरति पदार्थेषु आसक्तिं करोति अतएव स्वाभाविक आसक्तिरस्ति अस्वाभाविक आसक्तिवशात् आसक्ति इत्युक्ते रागद्वेष तत् रागद्वेषवशात् कर्माण्यपि आचरति स्वाभाविक पाप्मा अस्ति स्वाभाविक पाप्मा इति अग्रे विस्तरेण वर्ण्यते यो इंद्रियाभिमानी देहाभिमानी स्वभावेनैव स्वार्थाय कर्म करोति तत् स्वार्थबुद्धिरेव पाप्मा संगः इति शब्दं प्रयुक्ते उपनिषत्तु तृतीय ब्राह्मणम् अग्रे आयाति अग्रे आगमिष्यति पाप्मा संगः अंद्रे पापरूप आसक्तिः इति पाप इत्युक्ते एन ईविल आसक्ति एन ईविल अटैचमेंट पाप इत्युक्ते एन ईविल अर्थः एन ईविल अटैचमेंट दुष्ट अटैचमेंट इति दुष्टासक्तिः उत्तमासक्ति तो ईश्वरे आसक्तिर्भक्तिरूपो भवति सात्विक आसक्तिर्भवति न नेयं सात्विक आसक्तिः किन्तु दुष्ट आसक्तिः दुष्ट आसक्तिः इत्युक्ते स्वार्थासक्तिः ಅದರಿಂದ पाप्मासंगः कथम् उत्पन्नम् इत्युक्ते स्वाभाविकः एव जीवे वर्तते स्वाभाविक इत्युक्ते अविद्याकल्पित ಏಕೆಂದರೆ अविद्या स्वाभाविकी अविद्या इत्युक्ते अध्यासः स्वाभाविकः अतएव स्वाभाविक अविद्याकृतत्वात् पाप्मासंगः अंद्रे दुष्ट आसक्तिः अपि स्वाभाविकी एव अयं दुष्टासक्तिः पाप्मासंगः जीवे वर्तते सो तत् दुष्ट आसक्तिः या स्वाभाविक आसक्तिरस्ति सः मृत्युत्वेन वर्ण्यते यस्य स्वार्थः अस्ति स्वार्थबुद्धिरस्ति तेन स्वार्थबुद्ध्या स पापं करोति स्वार्थबुद्ध्या पापं करोति पापफलम् अनुभवति स्वार्थी भवति स्वार्थबुद्धिरेव पापबुद्धिः स एव मृत्युः पापबुद्धिरेव मृत्युः अतएव दट इन्स्टिंक्टिव स्वभावः द इन्स्टिंक्टिव नेचर ऑफ सेल्फिशनेस स्वाभाविक स्वार्थबुद्धिः मृत्यु इति अत्र वर्ण्यते अत्र वर्णित मृत्युः अन्यादृशः तत्र अतीत ब्राह्मणे उक्त मृत्युः अन्यादृशः अष्टे स्वाभाविक पाप्मासंग विषयत्वात् अतिक्रमणस्य अत्रोक्तं तृतीय ब्राह्मणे उक्तम् अतिक्रमणं कस्य अतिक्रमणं विषयत्वात् इत्युक्ते तत् संबन्धीति
ಅಂದರೆ ಅತಿಕ್ರಮಣಂ ಉಚ್ಯತೆ ಕಿಂತು ಕಸ್ಯ ಅತಿಕ್ರಮಣಂ ಉಚ್ಯತೆ ಮೃತ್ಯೋರತಿಕ್ರಮಣಂ. ಸೊ ಮೃತ್ಯು ಕೀದೃಶಃ ಸ್ವಾಭಾವಿಕ ಯೋ ಸ್ವಾಭಾವಿಕಃ ಪಾಪ್ಮಾಸಂಗಃ ಸ ಸ್ವಾಭಾವಿಕ ಪಾಪ್ಮಾಸಂಗ ವಿಷಯತ್ವಾತ್, ಅಂದರೆ ಅದಕ್ಕೆ ಸೇರಿದ್ದು, ಅದಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಿದ್ದು. ವಿಷಯ ಇತಿ ವಿಷಯ ಕ್ಯಾನ್ ಮೀನ್ ಆಬ್ಜೆಕ್ಟ್, ವಿಷಯ ಕ್ಯಾನ್ ಮೀನ್ ಇಟ್ ಪರ್ಟೇನ್ಸ್ ಟು ಇಟ್ ಎಂದರ್ಥ. ಅತ್ರೋಕ್ತಂ ಅತಿಕ್ರಮಣಂ ಮೃತ್ಯೋರತಿಕ್ರಮಣಂ ಯದುಕ್ತಂ ತತ್ ಕಿಂ ವಿಷಯಕಂ ಇತ್ಯುಕ್ತೆ ಸ್ವಾಭಾವಿಕ ಪಾಪ್ಮಾಸಂಗ ವಿಷಯಕಂ ಅಸ್ತು ಆಖ್ಯಾಯಿಕಾ ಸಂಬಂಧ. ಅಗ್ರೆ ಉಚ್ಯತೆ ಅತ್ರ ಪ್ರಾರಂಭೆ ಏವ ತೃತೀಯ ಬ್ರಾಹ್ಮಣಸ್ಯ ಪ್ರಾರಂಭೆ ಕಾಚನ ಆಖ್ಯಾಯಿಕಾ ಉಚ್ಯತೆ. ಆಖ್ಯಾಯಿಕಾಯಾಂ ತಾತ್ಪರ್ಯಂ ಕಿಂ? ಆಖ್ಯಾಯಿಕಾ ಇತ್ಯುಕ್ತೆ ಕಥಾರೂಪ. ತತ್ ಕಥಾಯಾಃ ತಾತ್ಪರ್ಯಂ ಕಿಂ ಇತ್ಯುಕ್ತೆ ಕೋಸೌ ಸ್ವಾಭಾವಿಕಃ ಪಾಪ್ಮಾಸಂಗೋ ಮೃತ್ಯುಃ ಇತಿ. ಸಂದೇಹೋ ಜಾಯತೆ ಪಾಪ್ಮಾಸಂಗಃ ಪಾಪರೂಪ ಆಸಂಗಃ ಅಂದರೆ ಕುತ್ಸಿತ ಆಸಕ್ತಿ. ಕುತ್ಸಿತ ಅಂದರೆ ಕೆಟ್ಟದಕ್ಕೆ ಕುತ್ಸಿತ ಹೇಳ್ತೀವಿ, ದುಷ್ಟ. ದಟ್ ಕುತ್ಸಿತ ಆಸಕ್ತಿ ರೂಪ ಸ್ವಾಭಾವಿಕ ಮೃತ್ಯು ಇತಿ ಪೂರ್ವಮುಕ್ತಂ. ಕಸ್ಸಹ ಸ್ವಾಭಾವಿಕ ಆಸಕ್ತಿ ಸ್ವಾಭಾವಿಕ ಮೃತ್ಯು ಕುತ್ಸಿತ ಆಸಕ್ತಿ ಇತ್ಯುಕ್ತಂ ಕಸ್ಸಹ ತಸ್ಯ ಸ್ವರೂಪಂ ಕಿಂ ಕೀದೃಶಃ ಸಃ ಇತಿ ಸಂದೇಹೋ ಜಾಯತೆ. ಕೋ ಅಸೌ ಸ್ವಾಭಾವಿಕಃ ಪಾಪ್ಮಾಸಂಗೋ ಮೃತ್ಯುಃ ಕುತೋ ವಾ ತಸ್ಯ ಉದ್ಭವಃ? ಈ ಪಾಪ್ಮಾಸಂಗಃ ಮೃತ್ಯುಃ ಸ್ವಾಭಾವಿಕಃ ಮೂರುಚ್ಯತೆ. ಸಿ ಪಾಪ್ಮಾಸಂಗಃ ಏವ ಮೃತ್ಯುಃ ಇತ್ಯುಕ್ತಂ. ಅಯಂ ಮೃತ್ಯುಃ ಕೋಸೌ ಇತ್ಯುಕ್ತೆ ಕಃ ಕುತ್ರ ವರ್ತತೆ ಇತಿ ಪ್ರಥಮ ಪ್ರಶ್ನಃ. ಕುತೋ ವಾ ತಸ್ಯ ಉದ್ಭವಃ? ಕಥಂ ಅಂದರೆ ಕಸ್ಮಾದುತ್ಪನ್ನಂ ಕಸ್ಮಾದುತ್ಪನ್ನಂ ಇತಿ ದ್ವಿತೀಯ ಪ್ರಶ್ನಃ ಅಲ್ಲವೇ? ಕೇನ ವಾ ತಸ್ಯ ಅತಿಕ್ರಮಣಂ ಇತಿ ತೃತೀಯ ಪ್ರಶ್ನಃ. ತಸ್ಯ ಅತಿಕ್ರಮಣಂ ಕೇನ ಕ್ರಿಯತೆ? ಆದೌ ತಸ್ಯ ಸ್ವಭಾವಕ್ಕಃ ಕಥಮುತ್ಪನ್ನಂ? ಉತ್ಪತ್ತಿ ಇತ್ಯುಕ್ತೆ ಸ್ವಭಾವ ಏವ. ಉತ್ಪತ್ತಿ ಇಸ್ ಕ್ರಿಯೇಟೆಡ್ ಟು ನೋ ಇಟ್ಸ್ ನೇಚರ್. ತತ್ ಪೂರ್ವಮೇವ ಉಕ್ತಂ, ಪೂರ್ವಸ್ಮಿನ್ ಪಾಠೆ ಉಕ್ತಂ. ಉತ್ಪತ್ತಿ ಕಿಮರ್ಥಮುಚ್ಯತೆ ಇತ್ಯುಕ್ತೆ ತತ್ ಸ್ವಭಾವವೇದನಾಯ ಉತ್ಪತ್ತಿರುಚ್ಯತೆ. ಯಸ್ಮಾದುತ್ಪತ್ಯತೆ ತತ್ತಸ್ಯ ಸ್ವಭಾವೋ ಭವತಿ. ಸುವರ್ಣಾದುತ್ಪನ್ನಂ ಸುವರ್ಣರೂಪಂ ಭವತಿ, ಸುವರ್ಣಮಯಂ ಭವತಿ. ಮೃದಃ ಉತ್ಪನ್ನಂ ಮೃಣ್ಮಯಂ ಭವತಿ. ಏವಂ ಕಿಲ? ಜಲಾದುತ್ಪನ್ನಂ ಜಲಮಯಂ ಭವತಿ. ಯಸ್ಮಾದುತ್ಪನ್ನಂ ತನ್ಮಯಂ ಭವತಿ, ತತ್ತಸ್ಯ ಸ್ವರೂಪಂ ಭವತಿ. ಅತಯೇವ ಕಾರಣಾನ್ವೇಷಣಂ ಕಿಮರ್ಥಂ? ಕಸ್ಮಾದುತ್ಪನ್ನಮಿತ್ಯುಕ್ತೆ ತಸ್ಯ ಸ್ವಭಾವಕ್ಕಃ ಇತಿ ವೇತ್ತುಂ ಶಕ್ಯತೆ. ಅತಯೇವ ಕೋಸೌ ಸ್ವಭಾವಿಕಃ? ಕೋಸೌ ಇತ್ಯುಕ್ತೆ ವಾಟ್ ಈಸ್ ಇಟ್? ಕುತ್ರ ಅಸ್ತಿ? ಕುತ್ರ ಅಸ್ತಿ ಅಸ್ಮತ್ ಅನುಭವೇ ದರ್ಶನೀಯಃ ಪ್ರಥಮ ಪ್ರಶ್ನಃ. ತಸ್ಯ ಸ್ವರೂಪಂ ಕಿತಿ ದ್ವಿತೀಯ ಪ್ರಶ್ನಃ. ಕುತೋ ವಾ ತಸ್ಯ ಉದ್ಭವಃ? ಕಸ್ಮಾದುತ್ಪನ್ನಂ ಇತ್ಯುಕ್ತೆ ಕೇನ ಕಾರಣಾತ್? ಕೇನ ಕಾರಣಾದುತ್ಪನ್ನಂ? ಕೇನ ಕಾರಣೇನ ತಾದೃಶಃ ಮೃತ್ಯುಃ ತಾದೃಶ ಸ್ವಾಭಾವಿಕ ದೋಷಃ ಅಸ್ಮಾಸು ವರ್ತತೆ. ಸ್ವಾಭಾವಿಕ ದೋಷಃ ಜೀವೇ ಕಿಮರ್ಥಂ ವರ್ತತೆ? ತಸ್ಯ ಉತ್ಪತ್ತಿರ್ವಕ್ತವ್ಯ ದ್ವಿತೀಯ ಪ್ರಶ್ನಃ. ತಸ್ಯ ಅತಿಕ್ರಮಣಂ ಕೇನ ಸಾಧನೇನ ಅತಿಕ್ರಮಣಂ ಭವತಿ? ತೃತೀಯ ಪ್ರಶ್ನಃ ಕೇನ ವಾ ತಸ್ಯ ಅತಿಕ್ರಮಣಂ? ಸ್ವಾಭಾವಿಕ ದೋಷಃ ಸ್ವಾಭಾವಿಕ ದೋಷಸ್ಯ ಅತಿಕ್ರಮಣಂ ಕಿಂ? ಕಥಂ ವಾ? ಸ್ವಾಭಾವಿಕ ದೋಷಸ್ಯ ಅತಿಕ್ರಮಣಂ ಕಿಂ? ಅತಿಕ್ರಮಣಮಿತ್ಯುಕ್ತೆ ಕೋ ಅರ್ಥಃ? ಕಥಂ ತತ್ ಅತಿಕ್ರಮ್ಯತೆ? ಅತಿಕ್ರಮಣಂ ಅಂದರೆ ಏನು? ಅದನ್ನು ಹೇಗೆ ಸಾಧಿಸಬಹುದು? ಕಥಂ ವಾ ತತ್ ಸಾಧ್ಯತೆ ಇತ್ಯೇತಸ್ಯ ಅರ್ಥಸ್ಯ ಪ್ರಕಾಶನಾಯ. ಇತ್ಯೇತಸ್ಯ ಅರ್ಥಸ್ಯ ಇತ್ಯುಕ್ತೆ ಚತುರ್ವಿಧ ಅರ್ಥಸ್ಯ ಪ್ರಕಾಶನಾಯ ಆಖ್ಯಾಯಿಕಾ ಆರಭ್ಯತೆ. ಅಂದರೆ ಅಲ್ಲಿ ಹೇಳಿದ್ದರಲ್ಲ, ಉದ್ಭವ ಪ್ರಕಾಶನಾರ್ಥಂ ಇತಿ. ಕರ್ಮಜ್ಞಾನಯೋರುದ್ಭವ ಪ್ರಕಾಶನಾರ್ಥಂ ಇತಿ. ಅಂದರೆ ಈ ಮೃತ್ಯೋರತಿಕ್ರಮಣೇನ, ಮೃತ್ಯು ಇತ್ಯುಕ್ತೆ ಸ್ವಾಭಾವಿಕ ದೋಷಃ ನಶ್ಯತಿ. ಕರ್ಮಯೋಗ ರೂಪ ಉಪಾಸನಂ, ಕರ್ಮಯೋಗ ರೂಪ ಕರ್ಮ, ಭಕ್ತಿರೂಪ ಉಪಾಸನಂ. ಕರ್ಮಯೋಗ ರೂಪ ಅಂದರೆ ಈಶ್ವರೋಪಾಸನಂ, ಈಶ್ವರ ಭಕ್ತಿರೂಪ ಉಪಾಸನಂ ಭವತಿ. ಈಶ್ವರ ಸೇವಾರೂಪ ಕರ್ಮಯೋಗೋ ಭವತಿ. ಅಂದರೆ ನಿಸ್ವಾರ್ಥ ಕರ್ಮ ಭಕ್ತಿರೂಪ ಉಪಾಸನ.
ಏತದ್ವಯಂ ಕಥಮುತ್ಪನ್ನಮಿತ್ಯುಕ್ತೆ ಈ ಸ್ವಾಭಾವಿಕ ದೋಷತ್ಯಾಗೇನೈವ ತತ್ ಬ್ರಹ್ಮಲೋಕ ಪ್ರಾಪ್ತಿ ಸಾಧಕಂ ಬ್ರಹ್ಮಲೋಕ ಪ್ರಾಪ್ತಿ ಸಾಧಕಂ ಕರ್ಮ ಸಾಧಕಂ ಉಪಾಸನ ಉತ್ಪದ್ಯತೆ. ಅದು ಇಲ್ಲಿ ಹೇಳುವುದು. ವಿಭೇದ ಗೊತ್ತಾಯ್ತಲ್ಲ. ಕಥಂ ಇತೀಗ ಮಂತ್ರ ಮುಂಚೆ ದೇವಾನಾಂ ಉದ್ಗೇತೇನ ಅಸುರಾಣಾಂ ಉಚ್ಚಿಕ್ರಮಿಷ ಆಸ್ತಪಸ್ ದ್ವಯಾಃ ಅತ್ರ ಈಗ ಆಖ್ಯಾಯಿಕಾ ಉಚ್ಯತೆ. ಆಖ್ಯಾಯಿಕಾಯಾಂ ಏತೆ ವಿಷಯಾಃ ಪ್ರತಿಪಾದ್ಯಂತೆ. के विषयाः अत्रोक्ताः चतु प्रश्नाः. आख्यायिकायाम् आख्यायिकारूपेण प्रतिपाद्यन्ते. आख्यायिकां पठावः द्वयः प्राजापत्या देवाश्च असुराश्च. केवलं मंत्रार्थं संक्षेपेण उक्त विस्तरेण भाष्यार्थं वक्ष्यामि. द्वयाः प्राजापत्याश्च प्रजापतेः पुत्राः प्राजापत्याः. प्रजापतेः पुत्राः द्विविधाः सन्ति. द्वयाः इत्युक्ते द्विविधाः सन्ति. केते देवाश्च असुराश्च. प्रजापतिपुत्राः देवाः सन्ति असुराः सन्ति. अस्य अर्थः सृष्टौ सदा उत्तमः अधमः उभयमपि भवति. सज्जनः दुर्जनः. सज्जनः दुर्जनः इति उभयविधजनाः प्रपञ्चे वर्तन्ते. सृष्टिः केवल उत्तमजनानां केवल उत्तमगुणानाम् उत्पत्तिः कर्तुं न शक्यते. यत्र उत्तमो भवति अधमोपि भवति. यत्र सज्जनो भवति तत्र दुर्जनोपि भवति. अतएव बिकास् उभयोरपि रिलेटिव् सापेक्षत्वात् उभयोः सापेक्षत्वात् परिमितप्रपञ्चे परमात्मा तु अनन्तः सर्वव्यापकः. अनन्ते सर्वव्यापके गुणदोषौ न स्तः. किन्तु सृष्टिस्वभावे गुणदोषौ उभौ अपि अंतर्भवतः. गुणदोषाभ्यां विना केवल गुणरूप प्रपंचः स्रष्टुं न शक्यते. उभावपि भवतः एव. ततः कनीयसा एव देवाः. कनीयसा इत्युक्ते अल्पसंख्याकाः. देवाः अल्पसंख्या. सज्जनाः सदापि अल्पीयांसः भवन्ति. सज्जनाः सर्वदा अल्पीयांसः भवन्ति. ततः कनीयसा एव देवाः. जायसा असुराः. जायांसः असुराः भवन्ति. अधिकसंख्यया भवन्ति असुराः. दुर्जनाः अधिकसंख्यया भवन्ति. किं कारणमत्र भाष्ये उच्यते. अधुनैव वदामि. कुत इति चेत् संस्कारवशात् तपोबलात् साधनबलात् सज्जना भवन्ति. वित् ए गुड एजुकेशन and culture sajjana people become sajjanas. But if he is not educated and cultured, then naturally he will become a wicked person. स्वभावेनैव जनाः दुर्जनाः भवन्ति. ते by education and culture विद्यया संस्कारेण तपोबलेन च साधनबलेन च. विद्या इत्युक्ते साधनबलेन इत्यर्थः. साधनबलेन विद्याबलेन च सज्जना भवन्ति. स्वाभाविकदोषान् अपनीय स्वाभाविकस्वार्थं रागद्वेषं च त्यक्त्वा शास्त्रवाक्यं शास्त्र आज्ञां परिपालयन् स्वकीय रागद्वेषादि दोषान् अपनीय सज्जनाः संस्कारवन्तो भवन्ति. अतएव सज्जनत्वम् अथवा सुजनत्वम् इति. सुजनत्वमेव सौजन्यमुच्यते. सज्जनत्वम् अथवा सुजनत्वम् अथवा सौजन्यं. सौजन्यं तु प्रयत्नसाध्यं. दौर्जन्यमित्युक्ते दुर्जनत्वम् अथवा दुष्टत्वं. दौष्ट्यं तु स्वभावसिद्धं. दुष्ट्यत्वं प्रयत्नं विना स्वभावसिद्धं. सौजन्यं तु संस्कारप्राप्यं अथवा साधनप्राप्यं प्रयत्नसाध्यम्. अतएव सर्वेपि प्रयत्नं न कुर्वन्ति. सर्वेपि सज्जनत्वाय प्रयत्नं न कुर्वन्ति. केचन एव कुर्वन्ति. अन्ये भोगपरायणाः स्वार्थिनः एव तिष्ठन्ति. बाहुल्येन जनाः एवमेव तिष्ठन्ति. अतएव दुर्जनाः अधिकसंख्यया भवन्ति. सज्जनाः अल्पसंख्यया भवन्ति. पश्य अस्मत् शास्त्रं कथं वदति. सर्वत्र न केवलम् अस्मिन् काले पूर्वकाले वा एतत् काले वा सर्वत्र जगति एवमेव वर्तते. किन्तु ते मन्यन्ते पूर्वम् अज्ञानयुगं येषु जन्मनः पूर्वम् अज्ञानयुगं सर्वेपि दुष्टाः आसन्, पापिनो आसन्.
अनन्तरकाले येसोः जन्मानन्तरं सर्वेपि सज्जनाः अभूवन्। ये येसुमतं प्राप्ताः येसुमते प्रविष्टाः सर्वेपि सज्जना अभूवन्। ये येसुमतम् अप्रविष्टाः ते सर्वेपि दुर्जनाः पापिनः ते नरकं गच्छन्ति इति। एवं सर्वेषां सामान्य समाजमेव सज्जनं दुर्जनम् इति विभजनं करोति, विभजति। सामान्य समाजमेव एते दैवजनाः एते दुर्जनाः, दैवजनाः एते सैतान् जनाः इति सामान्यजनानेनैव विभजति। अस्मत् शास्त्रं कथं करोति पश्य। प्रयत्नसाध्यं सौजन्यं सज्जनता प्रयत्नप्राप्ता, सज्जनत्वं प्रयत्नप्राप्तम्। एतत्तु सैन्टिफिक् दृश्यते, वैज्ञानिकं दृश्यते, अनुभववेद्यं दृश्यते। तत्र तु विश्वासमात्रेण सज्जना भवन्ति। तत्र गुणान् न पश्यन्ति, संस्कारं न पश्यन्ति। तत् समाजप्रवेशमात्रेण ते सज्जना भवन्ति। सज्जना भवन्ति इत्युक्ते तैः आचरिताः पापाः, तैराचरिताः दुष्कृत्यानि सर्वाण्यपि पुण्यान्येव। एवं किल पश्य। अन्ये सज्जनाः सन्ति चेदपि अन्ये इत्युक्ते स्वमतात् बहिर्भूताः, स्वमतात् बहिर्भूताः सज्जनाः संस्कारवन्तः उत्तमकार्यवन्तोपि ते पापिनो भवन्ति, ते नरकगामिनो एव भवन्ति इत्येवं विभजनं कुर्वन्ति, इत्येवं विभागं कुर्वन्ति। किन्तु अस्मत् शास्त्रं प्रयत्नसाध्यं स्वार्थं त्यजति तपोबलेन शास्त्राज्ञया गुरोस्सेवया देवतार्चनेन गुरोरर्चनेन मातापित्रोरर्चनेन धर्मस्य आचरणेन स्वार्थं त्यक्त्वा रागद्वेषादिकं त्यक्त्वा अविद्यां त्यक्त्वा य उत्तमः सज्जनो भवति स एव देवतारूपः। सर्वमपि प्रयत्नसाध्यं साधनसाध्यमेव। अस्मत् शास्त्रं तु साधनसाध्यमेव ब्रूते। ततः कनीयसा एव देवाः जायसा एव असुराः। अत एव सामान्येन असुराः अधिकसंख्यया भवन्ति लोके सर्वत्र सर्वकालेषु। सर्वत्र इत्युक्ते सर्वदेशेषु सर्वकालेषु। यत्र प्रयत्नविशेषो भवति, धर्माचरणं विशेषो भवति, यस्मिन् समाजे धर्माचरणाय प्रामुख्यता अस्ति, धर्माचरणमेव प्रधानभूतमस्ति, तत्र सज्जनाः अधिकसंख्यया दृश्यन्ते। यत्र धर्माचरणं, यस्मिन् समाजे धर्माचरणमस्ति, धार्मिकसमाजो भवति, तत्र सज्जनाः अधिकसंख्यया भवन्ति। तत्र पश्येत् सर्वेपि विशेषप्रयत्नशीलाः भवन्ति। रामराज्यम् इत्युक्ते कः? सर्वेपि प्रयत्नशीलाः स्वाभाविकजीवदोषान् परित्यज्य धर्ममाचरित्वा अनुष्ठाय ते सज्जना भवन्ति। अत एव रामराज्यं। ये धर्ममाचरन्ति, संस्कारं प्राप्नुवन्ति, उत्तमसंस्कारं सात्विकसंस्कारं, सद्गुणान् पालयन्ति अथवा सद्गुणान् शिक्षन्ते, ते धर्मात्मानो भवन्ति, अन्ये च दुरात्मानो भवन्ति। एवं प्रयत्नसाध्यत्वात् रामराज्यं कथं भवति इत्युक्ते रामराज्यमिति न कालस्य नाम। सर्वेषां विशेषप्रयत्नं धर्माचरणं यत्र क्रियते तत्रैव रामराज्यं भवति। सर्वेपि धर्मात्मानो भवेयुः। जायसा असुरः। रामराज्यम् इत्युक्ते सर्वेषां फ्री वित्तं लभ्यते, फ्री भोजनं लभ्यते, न किञ्चित् कर्तव्यं, यथेष्टम् आचर, यथेष्टम् अशान, यथेष्टं पिबा। एवं जना मन्यन्ते। रामराज्यम् इत्युक्ते कर्म न कर्तव्यं, प्रयत्नं साधनं न कर्तव्यं, उपविष्टः एव सर्वं लभ्यते इति स्वगृहे एव सर्वं प्राप्यते इति। न तथा। असुराः ते येषु लोकेषु अस्पर्धन्ता, ते असुराः देवाः अस्मिन् लोके अस्पर्धन्त, स्पर्धां कृतवन्तः। स्पर्धा इति काम्पिटिशन्, वैरं। स्पर्धा इत्युक्ते वैरं, काम्पिटिशन् कृतवन्तः। तेह देवाः ऊचुः। एवं स्पर्धमानाः, स्पर्धते इति आत्मनेपदप्रयोगम्। ते स्पर्धमानाः देवाः किम् ऊचुः, किम् अवदन्? हन्त असुरान् यज्ञे उद्गीतेन अत्ययाम इति। वयम् असुरान् उद्गीतेन, उद्गीत इति अग्रे उच्यते। उद्गीत इति तत्र उपासनं, प्राणोपासनम् उद्गीतमुच्यते।
अत्रोक्त उद्गीतः उद्गीतम् अन्यः छान्दोग्ये उद्गीत उपासनमस्ति तत्र अन्यः उद्गीतशब्दस्य तत्रोक्तः अर्थः अन्यः अत्रोक्तः अर्थः अन्यः अत्र उद्गीत इत्युक्ते प्राणोपासनं हिरण्यगर्भोपासनमेव प्राणोपासनं हिरण्यगर्भोपासनमेव अत्रोच्यते उद्गीतोपासनं तत्र उद्गीतम् इत्युक्ते कर्मांग उद्गीतं तत् ओङ्कारस्य सामगाने तत्र सामगाने ओङ्कार अंशो भवति स उद्गीतः इत्युच्यते स अन्यः तत् अत्यल्पः तत् प्रतीकोपासनमेव अत्रोक्तः अहङ्ग्रहोपासनम् अत्रोक्तम् अहङ्ग्रहोपासनं तत्रोक्तं कर्मांगोपासनं न केवलं प्रतीकमपि नास्ति कर्मांग उपासनं सारी पूर्वं प्रतीकम् उक्तं न कर्मांगोपासनं तत्रोक्तं कर्मांगोपासनम् अत्रोक्तं हिरण्यगर्भ अहङ्ग्रहोपासनम् अत एव देवाः अचिन्तयन् किमचिन्तयन् वयम् उद्गीतोपासनेन अति हिरण्यगर्भोपासनेन असुरान् जेष्यामः अत्ययाम अति अयाम इत्युक्ते अतीत्य गच्छाम इति अत्ययाम इत्युक्ते अतीत्य गच्छामः अतिक्राम्यामः इति असुरान् कथम् अतिक्राम्यामः यज्ञे उद्गीतोपासनं कृत्वा असुरान् जेष्यामः इति देवाः अचिन्तयन् अस्तु इग मंत्रे भाष्यं किंचित् भाष्ये विस्तरेण इत्युक्ते भाष्ये अर्थोपि अस्ति तदनन्तरम् एक चर्चापि अस्ति अत्र चर्चायाम् अनेक विषयाः प्रतिपाद्यन्ते ते अपि द्रष्टव्याः अस्तु भाष्यं पठामि प्राणानां देवासुरत्व प्रतिपादनं कथं द्वयाः द्विप्रकाराः द्वया इत्युक्तं मंत्रे पश्चात् द्वयाः प्राजापत्याः इति प्राजापत्याः प्रजापतिपुत्राः कति सन्ति द्वयाः द्विविधाः सन्ति अत एव अत्र उच्यते द्विप्रकाराः द्वौ पुत्रौ इति नार्थः द्विप्रकाराः पुत्राः ह इति द्वयाः ह शब्दो अस्ति ह शब्दस्य अर्थं भाष्यकारः ब्रूते ह इति पूर्ववत्ता अवद्योतकः इल्लेनो प्रिंटिंग मिस्टेक ಇದೆ पूर्ववत्तावद्योतकः ಎಂದು ಹೇಳಿಬಿಟ್ಟ पूर्ववत्तಲ್ಲ पूर्ववत्ता अवद्योतकः निपातः ಅಂದರೆ पूर्व ಹ ಅಂದರೆ ಹಿಂದೆ ಇತ್ತಲ್ಲ ಎಂದು ಹೇಳ್ತೀವಿ ನೋಡಿ ಪೂರ್ವಮಾಸೀತ್ ಅಂದರೆ ಇದ್ದಂತೆ ಎಂದು ಹೇಳ್ತಾರೆ ನೋಡಿ ಕನ್ನಡದಲ್ಲಿ ಹೀಗ ಆಯಿತಂತೆ ಪೂರ್ವ ಕಾಲದಲ್ಲಿ ವೆನ್ ವಿ ಟೆಲ್ ಎ ಸ್ಟೋರಿ ಲಾಂಗ್ ಎಗೋ ದೇರ್ ವಾಸ್ ಸಮಥಿಂಗ್ ಲೈಕ್ ದಟ್ ಒನ್ಸ್ ಅಪಾನ್ ಎ ಟೈಮ್ ದೇರ್ ವಾಸ್ ಲೈಕ್ ದಟ್ ಅಂದರೆ ಒನ್ಸ್ ಅಪಾನ್ ಎ ಟೈಮ್ ಅಂದರೆ ಇಟ್ ವಾಸ್ ಲೈಕ್ ದಟ್ ಅಂದರೆ ಇನ್ನೊಬ್ಬರ ರಿಪೋರ್ಟಿಂಗ್ ಹಾಗೆ ಹೇಳ್ತೀವಿ ಹಾಗೆ ಇದ್ದಂತೆ ತತ್ ಪೂರ್ವವತ್ತ ಅಂದರೆ ಪೂರ್ವವತ್ತ ಸೂಚಕಂ पूर्ववत्ता अवद्योतकः इत्युक्ते सूचकः पूर्ववत्ता ಅಂದರೆ अतीतकालीनता पूर्ववत्ता इत्युक्ते पूर्ववत्ता ಅಂದರೆ अतीतकालीनत्व सूचकः ಅಂದರೆ ಹಿಂದೆ ಆಯಿತಂತೆ ಎಂದು ಹೇಳುವುದಕ್ಕೆ ಹ ಸಂಸ್ಕೃತೆ ಹ ಇತ್ಯುಕ್ತೆ ಕಥಾಪ್ರಸಂಗೆ ಉಚ್ಯತೆ ಕಥಾಕಥನ ಪ್ರಸಂಗೆ ಹೀಗೆ ಆಯಿತಂತೆ ಪೂರ್ವಕಾಲದಲ್ಲಿ ಎಂದು ಹೇಳ್ತೀವಲ್ಲ तत् हा शब्दः पूर्वकालीनत्वसूचकः ಅಂದರೆ ಬಹುದೀರ್ಘಕಾಲೀನ ಪ್ರಾಚೀನ ಕಥೇಯಂ ಇತಿ सूचकः पूर्ववत्ता अवद्योतकः निपातः हकार इति निपातः तत्र तस्य अर्थम् इतोपि विस्तरेण वदति भाष्यकारः वर्तमानप्रजापतिः अस्मिन् काले यो प्रजापति अस्ति अस्मिन् काले इत्युक्ते अस्मिन् युगे अस्मिन् कल्पे यो प्रजापतिरस्ति सः पूर्वजन्मनि यद्वृत्तं तत् अवद्योतयति ह शब्दः पूर्वजन्मनि प्रजापतिः आसीत् इति अत्र कथा सूचयति द्वयाः ಅಂದರೆ पूर्वजन्मनि प्रजापतिरेवमासीत् इति पूर्वजन्मनि यद्वृत्तं वृत्तम् इत्युक्ते यदभूत्
ತತ್ ಅವದ್ಯೋತಯತಿ ಹ ಶಬ್ದೇನ. ಅಂದರೆ ಪೂರ್ವಂ ಹೀಗೆ ಆಯಿತು ಎಂದು ಹೇಳುವುದಕ್ಕೆ ಹಕಾರ ಹೆಲಿಸ್ತದೆ. ಓಕೆ, ನಾವು ಪ್ರಾಜಾಪತ್ಯ ದ್ವಯಾ ಪ್ರಾಜಾಪತ್ಯ ಇತ್ಯುಕ್ತಂ ಮಂತ್ರೆ. ಪ್ರಾಜಾಪತ್ಯ ಇತಿ ಶಬ್ದಸ್ಯರ್ಥಃ ಪ್ರಜಾಪತೆ ಅಪತ್ಯಾ ಪ್ರಾಜಾಪತ್ಯ. ಪ್ರಜಾಪತೆ ವೃತ್ತಜನ್ಮಾವಸ್ಥಸ್ಯ ಅಪತ್ಯಾನಿ ಪ್ರಾಜಾಪತ್ಯಾ. ಪ್ರಜಾಪತೆ ಅಪತ್ಯಾನಿ, ಅಪತ್ಯಾನಿ ಜಾನಾಸಿ ಅಪತ್ಯಂ? अपत्यम इत्युक्ते किमुच्यते? संतानं, बालाः संतानम् उत्पन्नाः. प्रजापतेः वृत्तजन्मावस्थस्य, वृत्त इत्युक्ते अतीतजन्म, अतीतजन्मावस्थस्य प्रजापतेः अपत्यानि. पूर्वजन्मनि प्रजापतेः अपत्यानि आसन्ते असुराः देवाः. प्रजापत्याः ओके के ते प्रजापतेरपत्यानि अपत्यानि आसन् के ते प्राजापत्याः के इति देवाश्च असुराश्च. अपत्यमिति सदा नपुंसकलिङ्गः. अपत्यानि इत्युक्ते कानितानि इति वक्तव्यम्. अपत्यानि इत्युक्ते कानितानि इति वक्तव्यं. किन्तु प्राजापत्याः इत्युक्तम्, अत एव पुंलिङ्गशब्दः. अत एव के ते प्राजापत्याः. देवाश्च असुराश्च. देवाः के असुराः के? तेषां देवाः के असुराः के अत्र वर्ण्यते. पश्य, तस्यैव प्रजापतेः प्राणाः वागादयः. कथं पुनस्तेषां देवासुरत्वम् इत्युच्यते? प्रजापतेः अपत्यानि कानि? प्रजापतेः अपत्यानि प्राणाः भवन्ति. ऐतरेयभाष्ये पठितं कैतरेयमन्त्रे प्रजापतिताः उत्पन्नाः देवाः अवतः के? इन्द्रियाणि मनांसि च. एवमेव खलु कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि एतदेव प्रजापतेः सन्तानं. तत्र उक्तं खलु, स्मरसि? अस्तु अस्तु. अत एव तस्यैव प्रजापतेः प्राणाः. प्राणशब्दः इन्द्रियार्थेपि प्रयुज्यते इत्येतत् पूर्वमपि उक्तमेव. प्राणशब्दः वागादि इन्द्रियेषु कर्मेन्द्रिय ज्ञानेन्द्रियार्थे अपि प्राणशब्दः प्रयुज्यते. किन्तु तर्हि प्राणापान अपान पञ्चप्राणाः सन्ति. तर्हि प्राणशब्दस्य पञ्चप्राणाः अर्थः, इन्द्रियाणि अपि अर्थः, कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि. यदि प्राणशब्दस्य उभावपि अर्थौ भवतः तर्हि तत्र किं भवति? व्यामोहो भवति. विवेकः अविवेको भवति. विवेकः न जायते. कथं विवेकः? उभयोः विवेकः कथम् इत्युक्ते, पञ्चप्राण यदा पञ्चप्राणः अर्थो भवति तदा मुख्यप्राणः उच्यते. यदा इन्द्रियादयो भवन्ति सामान्येन प्राणाः उच्यन्ते. प्राणाः इत्युक्ते इन्द्रियाणि, किन्तु मुख्यप्राण इत्युक्ते पञ्चप्राणाः. प्राणापान अपान उदानः समानाः इति पञ्चप्राणाः. तत् मुख्यप्राणः उच्यते. अयं मुख्यप्राणः एव हिरण्यगर्भार्थे उच्यते. किन्तु माध्वसम्प्रदाये मुख्यप्राण इत्युक्ते वायुदेवता पृथकेव. हिरण्यगर्भणः ब्रह्मदेवा तु पृथकेव वायुदेवः तत्र. किन्तु अस्मात् वायुदेवः एव प्राणशब्देन अत्र नोच्यते. मुख्यप्राण इत्युक्ते हिरण्यगर्भ एव. क्वचिदेव भवेत्, क्वचित् विशेषसन्दर्भे, किन्तु सामान्येन मुख्यप्राणस्तु हिरण्यगर्भ एव. हिरण्यगर्भ इत्युक्ते स एव सगुणब्रह्म. तस्यैव प्रजापतेः प्राणाः वागादयः. तस्याः प्राणाः के? वागादयः. ते कथं पुनः तेषां देवासुरत्वं? तस्य अपत्यानि इत्युक्ते तस्य सन्तानं किं? तस्यैव प्रजापतेः प्राणाः वागादयः. प्राजापत्याः के इत्युक्ते सन्तानरूपाः. वागादयः इत्युक्ते इन्द्रियाण्येव तस्य सन्तानभूतानि. तर्हि कथं ते देवाः असुराः भवन्ति? इन्द्रियाणि सर्वाण्यपि हिरण्यगर्भात् उत्पन्नानि इन्द्रियाणि देवतारूपा एव भवन्ति. असुरत्वं कथं? देवत्वम् अवगम्यते. तत्र तु देवत्वमुक्तं. तत्र ऐतरेय उपनिषदि प्रजापतेः उत्पन्नाः इन्द्रिय अधिष्ठानदेवताः एव. इन्द्रियाधिष्ठानभूताः देवता भवन्ति. चक्षुरिन्द्रियं वा श्रोत्रेन्द्रियं वा सर्वस्य इन्द्रियस्य अधिष्ठानभूतः देव एव. तर्हि असुराः कथम् उत्पन्नाः?
अयं प्रश्नः सर्वेषाम् इन्द्रियाधिष्ठानभूताः देवा एव सन्ति कथं पुनस्तेषाम् असुरत्वम् उच्यते ಟೈಮ್ ಆಯ್ತು ಇದಕ್ಕೋಸ್ಕರ ಅಂದರೆ ಅಸುರತ್ವಂ ಕಥಂ ಅಂದರೆ ಇಲ್ಲಿ ಭಾಷ್ಯಕಾರರು ಹೇಳ್ತಾರೆ ದೇವತ್ವಂ ಅಸುರತ್ವಂ ಈ ಅನಂತರ ವಾಕ್ಯದ್ವಯಮಸ್ತಿ ಏತತ್ತು ಅಂಡರ್ಲೈನ್ ಕರ್ತವ್ಯ ಅದೋ ರೇಖಾಂಕಿತವ್ಯ ತವ್ಯೇ ಏತದ್ ವಾಕ್ಯದ್ವಯಂ ಅಂದರೆ ಪ್ರಮುಖ ವಾಕ್ಯಾನಿ ಇತ್ಯರ್ಥ ಪ್ರಧಾನಭೂತಾನಿ ಏತಾನಿ ವಾಕ್ಯಾನಿ. ಸೊ ಈಗ ಹೇಳುವಕ್ಕೆ ಹೋದರೆ ಸುಮ್ಮನೆ ಓದಿಬಿಡ್ತೀನಿ. ಶಾಸ್ತ್ರಜನಿತ ಜ್ಞಾನಕರ್ಮಭಾವಿತಾ ದ್ಯೋತನಾತ್ ದೇವಾ ಭವಂತಿ ತೇ ಏವ ಸ್ವಾಭಾವಿಕ ಪ್ರತ್ಯಕ್ಷಾನುಮಾನಜನಿತ ದುಷ್ಟ ಪ್ರಯೋಜನ ಕರ್ಮಜ್ಞಾನ ಭಾವಿತ ಅಸುರ. ನೋಡಿ ಎಷ್ಟು ಉದ್ದ ಸಮಾಸ, ಮೈ ಗಾಡ್ ಅಲ್ಲವೇ. ಸಿ ತೇವ ಸ್ವಾಭಾವಿಕ ಪ್ರತ್ಯಕ್ಷಾನುಮಾನಜನಿತ ದುಷ್ಟ ಪ್ರಯೋಜನ ಕರ್ಮಜ್ಞಾನ ಭಾವಿತಾ ಅಸುರಾಃ ಸ್ವೇಷ್ವೇವ ಅಸುಷು ರಮಣಾತ್ ಸುರೇಭ್ಯೋ ಬಾ ದೇವೇಭ್ಯೋ ಅನ್ಯತ್ವಾತ್ ಅಸುರಾಃ. ಸ ನಾವು ಲಕ್ಷಣಂ ಕರೋತಿ ಅಸುರಾಃ ಕೆ ದೇವಾಃ ಕೆ ಇತಿ ತೇಷಾಂ ಸ್ವಭಾವವರ್ಣನಪೂರ್ವಕಂ ತೇಷಾಂ ಲಕ್ಷಣಂ ಕರೋತಿ. ಹಿ ಡಿಫೈನ್ಸ್ ದೆಮ್ ಬೈ ಡಿಫೈನಿಂಗ್ ದೇರ್ ಎಕ್ಸ್ಪ್ಲೇನಿಂಗ್ ದೇರ್ ಸ್ವಭಾವಃ. ಸ್ವಭಾವವರ್ಣನಪೂರ್ವಕಂ ತೇಷಾಂ ಲಕ್ಷಣಂ ಕರೋತಿ. ತಲ್ಲಕ್ಷಣಂ ಶ್ವ ವಕ್ಷಾಮಃ ಅಲ್ಲವೇ. ಆಯಿತು, ಟೈಮ್ ಆಯಿತು. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ.